हरी। शरणमद आला आणि वाया गेला, दाखवा दाखवा ऐसा कोणी। जो जो मद भजे दैशा दैशा भावे, तैसा तैसा पावे मीही त्यासी। तुमचा मी भार वाहिन सर्वथा, नभे ही अन्यथा वचन माझे। जाणा येथे आहे सहाय सर्वास, मागे दे दे त्यास ते लाभे। माझा जो जाहला काया वाचा मनी, तयाचा मी ऋणी सर्व काळ। काय म्हणे तोची तोची झाला धन्य, झाला जो अनन्य माझ्या पायी। आज सोमवार असल्याने सायंकाळी 6 वाजता धूप आरती शुरू होईल। आज श्रावणी सोमवार होने के कारण शाम 6 बजे धूप आरती शुरू होगी। आता शिर्डी माझे पंढरपूर ही आरती होईल। आरती नंतर दर्शनास प्रारंभ होईल। अब शिर्डी माझे पंढरपूर यह आरती होगी। आरती के बाद दर्शन कतार शुरू होगी। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरि ओम। इमं देवा असपत्नगो सुवध्वं महते क्षत्राय महते ज्येष्ठाय महते जानराज्यायेन्द्रस्येन्द्रियाय इमम मुख्यपुत्रम मुख्यै पुत्रमस्यै विष एकवो मी राजा सोमोऽस्माकं ब्राह्मणानागुराजा नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नागल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तं प्रसन्नं पद्मासीनं समन्तास्तुतमवरगणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। प्रातः पूजनार्थे गन्धाक्षत पुष्पैः सम्पूज्य अथ धूपः वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः आग्र्यः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। धूपमाघ्रापयामि साज्यञ्जवर्ति संयुक्तं वह्निना योजितं मया दीपं गृहाण देवेश त्रैलोक्यतिमिरापः। दीपं दर्शयामि दीपानान्तरेण नैवेद्यं निवेदयामि। चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रं प्रोक्षयेत्। सत्यं वरदेन वर्घिञ्जामि धेनुमुद्रयाममृतीकृत्य ग्रासमुद्रया ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोद्वर्तनार्थे चन्दनं समर्पयामि। तथा च मङ्गलारार्तिकदीपं दर्शयामि। शिर्डी माझे पंढरपूर साई बाबा रमावर, बाबा रमावर साई बाबा रमावर। शुद्ध भक्ती चंद्रभागा भाव पुंडलिक जागा, पुंडलिक जागा भाव पुंडलिक जागा। याहो याहो अवघे जन करू बाबांसी वंदन, साईंसी वंदन करू बाबांसी वंदन। गडू म्हणे बाबा साई धाव पाव माझे आई, पाव माझे आई धाव पाव माझे आई। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।